अथ 37 सर्गः। सा सीतावचनम् श्रुत्वा पूर्णचन्द्रनिभानना हनूमन्तमुवाचेदम् धर्मार्थसहितम् वचः। अमृतम् विषसम्पृक्तम् त्वया वानरभाषितम्, यच्च नान्यमना रामो यच्च शोकपरायणः। ऐश्वर्ये वा सुविस्तीर्णे व्यसने वा सुदारुणे, रज्ज्वेव पुरुषम् बद्ध्वा कृतान्तः परिकर्षति। विधिर्नूनमसंहार्यः प्राणिनाम् प्लवगोत्तमा, सौमित्रिम् माम् च रामम् च व्यसनैः पश्य मोहितान्। शोकस्यास्य कथम् पारम् राघवोऽधिगमिष्यति, प्लवमानः परिक्रान्तो हतनौ सागरे यथा। राक्षसानाम् वधम् कृत्वा सूदयित्वा च रावणम्, लङ्कामुन्मथिताम् कृत्वा कदा द्रक्ष्यति माम् पतिः। स वाच्यः सन्त्वरस्वेति यावदेव न पूर्यते, अयम् संवत्सरः कालस्तावद्धि मम जीवितम्। वर्तते 10मो मासो द्वौ तु शेषौ प्लवङ्गमा, रावणेन नृशंसेन समयो यः कृतो मम। विभीषणेन च भ्रात्रा मम निर्यातनम् प्रति, अनुनीतः प्रयत्नेन न च तत्कुरुते मतिम्। मम प्रतिप्रदानम् हि रावणस्य न रोचते, रावणम् मार्गते सङ्ख्ये मृत्युः कालवशम् गतम्। ज्येष्ठा कन्या कला नाम विभीषणसुता कपे, तया ममैतदाख्यातम् मात्रा प्रहितया स्वयम्। अविन्ध्यो नाम मेधावी विद्वान् राक्षसपुङ्गवः, धृतिमान् शीलवान् वृद्धो रावणस्य सुसम्मतः। रामात् क्षयमनुप्राप्तम् रक्षसाम् प्रत्यचोदयत्, न च तस्य स दुष्टात्मा शृणोति वचनम् हितम्। आशंसेयम् हरिश्रेष्ठ क्षिप्रम् माम् प्राप्स्यते पतिः, अन्तरात्मा हि मे शुद्धस्तस्मिंश्च बहवो गुणाः। उत्साहः पौरुषम् सत्त्वमानृशंस्यम् कृतज्ञता, विक्रमश्च प्रभावश्च सन्ति वानरराघवे। 14 सहस्राणि राक्षसानाम् जघानयः, जनस्थाने विना भ्रात्रा शत्रुः कस्तस्य नोद्विजेत्। न स शक्यस्तु लयितुम् व्यसनैः पुरुषर्षभः, अहम् तस्यानुभावज्ञा शक्रस्येव पुलोमजा। शरजालांशुमाञ्छूरः कपे रामदिवाकरः, शत्रुरक्षोमयम् तोयमुपशोषम् नयिष्यति। इति सञ्जल्पमानाम् ताम् रामार्थे शोककर्षिता, अश्रुसम्पूर्णवदनामुवाच हनुमान् कपिः। श्रुत्वैव च वचो मह्यम् क्षिप्रमेष्यति राघवः, चमोम् प्रकर्षन् महतीम् हर्यर्क्षगणसङ्कुलाम्। अथवा मोचयिष्यामि त्वामद्यैव स राक्षसात्, अस्माद्दुःखादुपारोह मम पृष्ठमनिन्दिते। त्वाम् त्वपृष्ठगताम् कृत्वा सन्तरिष्यामि सागरम्, शक्तिरस्ति हि मे वोढुम् लङ्कामपि स रावणाम्। अहम् प्रस्रवणस्थाय राघवायाद्य मैथिली, प्रापयिष्यामि शक्राय हव्यम् हुतमिवानलः। द्र्यक्ष्यस्यद्यैव वैदेहि राघवम् सह लक्ष्मणम्, व्यवसाय समायुक्तम् विष्णुम् दैत्यवधे यथा। त्वद्दर्शनकृतोत्साहमाश्रमस्थम् महाबलम्, पुरन्दरमिवासीनम् नगराजस्य मूर्धनि। पृष्ठमारोह मे देवि मा विकाङ्क्षस्व शोभने, योगमन्विच्छ रामेण शशाङ्केनेव रोहिणी। कथयन्तीव शशिना सङ्गमिष्यसि रोहिणी, मत्पृष्ठमधिरोहत्वम् तराकाशम् महार्णवम्। न हि मे सम्प्रयातस्य त्वामितो नयतोऽङ्गने, अनुगन्तुम् गतिम् शक्ताः सर्वे लङ्कानिवासिनः। यथैवाहमिह प्राप्तस्तथैवाहमसंशयम्, यास्यामि पश्य वैदेहि त्वामुद्यम्य विहायसम्। मैथिली तु हरिश्रेष्ठा श्रुत्वा वचनमद्भुतम्, हर्षविस्मित सर्वाङ्गी हनूमन्तमथाब्रवीत्।
हनूमन्दूरमध्वानम् कथम् माम् नेतुमिच्छसि तदेव खलु ते मन्ये कपि त्वम् हरियूथप कथम् चाल्पशरीरस्त्वम् मामितो नेतुमिच्छसि सकाशम् मानवेन्द्रस्य भर्तुर्मे प्लवगर्षभा सीतायास्तु वचः श्रुत्वा हनूमान् मारुतात्मजः चिन्तयामास लक्ष्मीवान्नवम् परिभवम् कृतम् न मे जानाति सत्त्वम् वा प्रभावम् वासिते क्षणा तस्मात् पश्यतु वैदेही यद्रूपम् मम कामतः इति सञ्चिन्त्य हनुमांस्तदा प्लवगसत्तमः दर्शयामास सीतायाः स्वरूपमरिमर्दनः स तस्मात् पादपाद्भीमानाप्लुत्य प्लवगर्षभः ततो वर्धितुमारेभे सीता प्रत्ययकारणात् मेरुमन्दरसङ्काशो बभौ दीप्तानलप्रभः अग्रतो व्यवतस्थे च सीताया वानरर्षभः हरिः पर्वतसङ्काशस्ताम्रवक्त्रो महाबलः वज्रदंष्ट्रनखो भीमो वैदेहीमिदमब्रवीत् स पर्वतवनोद्देशाम् साट्टप्राकारतोरणाम् लङ्कामिमाम् स नाथाम् वानयितुम् शक्तिरस्ति मे तदवस्थाप्यताम् बुद्धिरलम् देवि विकाङ्क्षया विशोकम् कुरु वैदेहि राघवम् सह लक्ष्मणम् तम् दृष्ट्वा चलसङ्काशमुवाच जनकात्मजा पद्मपत्रविशालाक्षी मारुतस्यौरसंसुतम् तव सत्त्वम् बलम् चैव विजानामि महाकपे वायोरिव गतिश्चापि तेजश्चाग्नेरिवाद्भुतम् प्राकृतोऽन्यः कथम् चेमाम् भूमिमागन्तुमर्हति उदधेरप्रमेयस्य पारम् वानरयूथप जानामि गमने शक्तिम् नयने चापि ते मम अवश्यम् सम्प्रधार्याशु कार्यसिद्धिरिवात्मनः अयुक्तम् तु कपिश्रेष्ठ मया गन्तुम् त्वया सह वायुवेगसवेगस्य वेगो माम् मोहयेत्तव अहमाकाशमासक्ता उपर्युपरि सागरम् प्रपतेयम् हि ते पृष्ठात् भूयो वेगेन गच्छतः पतिता सागरे चाहम् तिमिनक्रझशाकुले भवेयमाशु विवशा यादसामन्नमुत्तमम् न च शक्ष्ये त्वया सार्धम् गन्तुम् शत्रुविनाशना कलत्रवति सन्देहस्त्वयि स्यादप्यसंशयम् ह्रियमाणाम् तु माम् दृष्ट्वा राक्षसा भीमविक्रमाः अनुगच्छेयुरादिष्टा रावणेन दुरात्मना तैस्त्वम् परिवृतः शूरैः शूलमुद्गरपाणिभिः भवेस्त्वम् संशयम् प्राप्तो मया वीरकलत्रवान् सायुधा बहवो व्योम्निराक्षसास्त्वम् निरायुधः कथम् शक्ष्यसि संयातुम् माम् चैव परिरक्षितुम् युध्यमानस्य रक्षोभिस्ततस्तैः क्रूरकर्मभिः प्रपतेयम् हि ते पृष्ठाद्भयार्ता कपिसत्तमा अथ रक्षांसि भीमानि महान्ति बलवन्ति च कथञ्चित् साम्पराये त्वाम् जयेयुः कपिसत्तमा अथवा युध्यमानस्य पतेयम् विमुखस्य ते पतिताम् च गृहीत्वा माम् नयेयुः पापराक्षसाः माम् वा हरेयुस्त्वद्धस्ताद्विषसेयुरथापि वा अनवस्थौ हि दृश्येते युद्धे जयपराजयौ अहम् वापि विपद्येयम् रक्षोभिरभितर्जिता त्वत्प्रयत्नो हरिश्रेष्ठ भवेन्निष्फल एव तु कामम् त्वमपि पर्याप्तो निहन्तुम् सर्वराक्षसान् राघवस्य यशो हीये त्वया शस्तैस्तु राक्षसैः अथवादाय रक्षांसि न्यसेयुः संवृते हि माम् यत्र तेनाभिजानीयुर्हरयो नापि राघवः आरम्भस्तु मदर्थोऽयम् ततस्तव निरर्थकः त्वया हि सह रामस्य महानागमने गुणः मयि जीवितमायत्तम् राघवस्यामितौजसः भ्रातॄणाम् च महाबाहो तव राजकुलस्य च तौ निराशौ मदर्थम् च शोकसन्तापकर्षितौ सह सर्वर्क्षहरिभिस्त्यक्ष्यतः प्राणसङ्ग्रहम्
भर्तुर्भक्तिम् पुरस्कृत्य रामादन्यस्य वानरा नाहम् स्प्रष्टुम् स्वतो गात्रमिच्छेयम् वानरोत्तमा यदहम् गात्रसंस्पर्शम् रावणस्य गताबलात् अनीशा किम् करिष्यामि विनाथा विवशा सती यदि रामो दशग्रीवमिह हत्वा स राक्षसम् मामितो गृह्य गच्छेत तत्तस्य सदृशम् भवेत् श्रुताश्च दृष्टा हि मया पराक्रमा महात्मनस्तस्य रणावमर्दिनः न देवगन्धर्वभुजङ्गराक्षसा भवन्ति रामेण समाहि संयुगे समीक्ष्यतम् संयति चित्तकार्मुकम् महाबलम् वासवतुल्यविक्रमम् स लक्ष्मणम् को विषहेत राघवम् हुताशनम् दीप्तमिवानिलेरितम् स लक्ष्मणम् राघवमाजिमर्दनम् दिशागजम् मत्तमिव व्यवस्थितम् सहेतको वानरमुख्यसंयुगे युगान्तसूर्यप्रतिमम् शरार्चिषम् समे कपिश्रेष्ठ स लक्ष्मणम् प्रियम् स यूथपङ्क्षिप्रमिहोपपादय चिराय रामम् प्रतिशोककर्षिताम् कुरुष्व माम् वानरवीरहर्षिताम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 37 सर्गः।